श्रीगजेन्द्रमोक्षस्तोत्रम् श्रीशुक उवाच। एवं व्यवसितो बुद्ध्या समाधाय मनोहृदि जजाप परमं जाप्यं प्राग्जन्मन्यनुशिक्षितम्। गजेन्द्र उवाच। ॐ नमो भगवते तस्मै यत एतच्चिदात्मकम् पुरुषायादिबीजाय परेशायाभिधीमहि यस्मिन्निदं यतश्चेदं येनेदं य इदं स्वयं योऽस्मात् परस्माच्च परस्तं प्रपद्ये स्वयंभुवम्। यः स्वात्मनीतं निजमाययार्पितं क्वचिद्विभातं क्व च तत्तिरोहितम् अविद्धदृक्साक्षिभयं तदीक्षते स आत्ममूलोऽवतु मां परात्परः। कालेन पञ्चत्वमितेषु कृत्स्नषु लोकेषु पालेषु च सर्वहेतुषु तमस्तदासीद् गहनं गभीरं यस्तस्य पारे विविराजते विभुः। न यस्य देवा ऋषयः पदं विदुर् जन्तुः पुनः कोऽर्हति गन्तुमीरितुं। यथा नटस्याकृतिभिर्विचेष्टतो दुरत्ययानुक्रमणः समावतु दिदृक्षवो यस्य पदं सुमङ्गलम् विमुक्तसङ्गा मुनयः सुसाधवः चरन्त्यलोकव्रतमव्रणं वने भूतात्मभूताः सुहृदः समे गतिः। न विद्यते यस्य च जन्म कर्म वा न नामरूपे गुणदोष एव वा तथापि लोकाप्ययसम्भवाय यः स्वमायया तान्यनुकालमृच्छति तस्मै नमः परेशाय ब्रह्मणेऽनन्तशक्तये अरूपायोरुरूपाय नमः आश्चर्यकर्मणे नमः आत्मप्रदीपाय साक्षिणे परमात्मने नमो गिरां विदूराय मनसश्चेतसामपि सत्त्वेन प्रतिलभ्याय नैष्कर्म्येण विपश्चिता नमः कैवल्यनाथाय निर्वाणसुखसंविदे नमः शान्ताय घोराय मूढाय गुणधर्मिणे निर्विशेषाय साम्याय नमो ज्ञानधराय च। क्षेत्रज्ञाय नमस्तुभ्यं सर्वाध्यक्षाय साक्षिणे पुरुषायात्ममूलाय मूलप्रकृतये नमः सर्वेन्द्रियगुणदृष्टे सर्वप्रत्ययहेतवे असताक्षाय योक्ताय सदाभासाय ते नमः। नमो नमस्तेऽखिलकारणाय निष्कारणायाद्भुतकारणाय सर्वागमाम्नाय महार्णवाय नमोपवर्गाय परायणाय गुणारणिच्छन्नचिदूष्मपाय तत्क्षोभविस्फूर्जितमानसाय नैष्कर्म्यभावेन विवर्जितागम स्वयं प्रकाशाय नमस्करोमि। मातृप्रपन्नपशुपाशविमोक्षणाय मुक्ताय भूरिकरुणाय नमोलयाय स्वांशेन सर्वतनुहृन्मनसि प्रतीत प्रत्यग्दृशे भगवते बृहते नमस्ते। आत्मात्मजाप्तगृहवित्तजनेषु शक्तैर्दुष्प्रापणाय गुणसङ्गविवर्जिताय मुक्तात्मभेश्वरितये परिभाविताय ज्ञानात्मने भगवते नमः ईश्वराय यं धर्मका
कामार्थविमुक्तिकामा भजन्त इष्टां गतिमाप्नुवन्ति। किं त्वा शिशोराद्यपि देहमव्ययम् करोतु मे लभ्रदयो विमोक्षणम्। एकान्तिनो यस्य न कञ्चनार्थं वाञ्छन्ति ये वै भगवत्प्रपन्ना। अत्यद्भुतं तच्चरितं सुमङ्गलं गायन्त आनन्दसमुद्रमग्ना। तमक्षरब्रह्म परं परेशमव्यक्तमाध्यात्मिकयोगगम्यम्। अतीन्द्रियं सूक्ष्ममिवातिदूरमनन्तमाद्यं परिपूर्णमीडे। यस्य ब्रह्मादयो देवा वेदालोकाश्चराचरा नामरूपविभेदेन फल्गव्याचकलया कृता। यथा चिशोग्नेः सवितुर्गभस्तयो निर्यान्ति संयान्त्यसकृत्स्वरोचिषः। तथा यतोऽयं गुणसम्प्रवाहो बुद्धिर्मनः खानि शरीरसर्गा। स वै न देवासुरमर्त्यतिर्यं न स्त्री न षण्ढो न पुमान् न जन्तुः। नायं गुणः कर्म न सन्न चासन् निषेधशेषो जयतादशेषः। जिजीविषेणाहमिहामुया किम् अन्तर्बहिश्चावृतये भयोन्या। इच्छामि कालेन न यस्य विप्लवस्तस्यात्मलोकावरणस्य मोक्षम्। सोऽहं विश्वसृजं विश्वमविश्वं विश्ववेकसं। विश्वात्मानमजं ब्रह्म प्रणतोऽस्मि परं पदम्। योगरन्धितकर्माणो हृदि योगविभाविते। योगिनो यं प्रपश्यन्ति योगेशं तं नतोऽस्म्यहम्। नमो नमस्तुभ्यमसह्यवेग शक्तित्रयायाखिलधिगुणाय। प्रपन्नपालाय दुरन्तशक्तये कतीन्द्रियाणामनवाप्यवर्त्मने। नायं वेद स्वमात्मानं यच्छक्त्या हतं तं दुरत्ययमाहात्म्यं भगवन्तमितोऽस्म्यहम्। श्रीशुक उवाच एवं गजेन्द्रमुपवर्णितनिर्विशेषं ब्रह्मादयो विविधलिङ्गभिदाभिमाना। नैते यदोपसत्रिपुर्निखिलात्मकत्वात् तत्राखिलामरमयो हरिराविरासीत्। तं तद्वदार्थमुपलभ्य जगन्निवासः स्तोत्रं निशम्य दिविजैः सह संस्तुवद्भिः। छन्दोमयेन गरुडेन समुह्यमानश्चक्रायुधोऽप्यगमदाशु यतो गजेन्द्रः। सोऽन्तासरस्युर्बलेन गृहीत आर्तो दृष्ट्वा गरुत्मतिहरिं ख उपात्तचक्रम्। उत्क्षिप्य साम्बुजकरं गिरमाह कृत्स्रान्। नारायणाखिलगुरो भगवन्नमस्ते। तं वीक्ष्य पीडितमजा सहसावतीर्य सग्राहमाशु सरसा कृपयोज्जहार। ग्राहाद्विपाटितमुखादरिणा गजेन्द्रम् सम्पश्यतां हरिरमुमुच दुस्त्रियाणाम्। सम्पश्यतां हरिरमुमुच दुस्त्रियाणाम्। श्रीलक्ष्मीनारायणकवचम्। श्रीगणेशाय नमः। श्रीभैरव उवाच ॐ अधुना देवि वक्ष्यामि लक्ष्मीनारायणस्य ते कवचं मन्त्रगर्भं च वज्रपञ्जरकाख्यया। श्रीवज्रपञ्जरं नाम कवचं परमाद्भुतं रहस्यं सर्वदेवानां साधकानां विशेषतः। यं धृत्वा भगवान् देवः प्रसीदति परः पुमान्
यस्य धारणमात्रेण ब्रह्मालोकपितामहः ईश्वरोऽहं शिवो भीमो वासवोऽपि दिवस्पतिः सूर्यस्तेजो निधिर्देवी चन्द्रर्मास्तारकेश्वरः वायुश्च बलवान् लोके वरुणो यादसाम्पतिः कुबेरोऽपि धनाध्यक्षो धर्मराजो यमः स्मृतः यं धृत्वा सहसा विष्णुः संहरिष्यति दानवान् जघान रावणादिश्च किं वक्ष्येऽहमतः परम् कवचस्यास्य सुभगे कथितोऽयं मुनिः शिवः त्रिष्टुप्छन्दो देवता च लक्ष्मीनारायणो मतः रमाबीजं पराशक्तिस्तारं कीलकमीश्वरी भोगापवर्गसिद्ध्यर्थं विनियोग इति स्मृतः विनियोगः ॐ अस्य श्रीलक्ष्मीनारायणकवचस्य शिवऋषिः त्रिष्टुप्छन्दः श्रीलक्ष्मीनारायणदेवता श्रीं बीजं ह्रीं शक्तिः ॐ कीलकं भोगापवर्गसिद्ध्यर्थे पाठे विनियोगः अथ ध्यानं पूर्णेन्दुवदनं पीतवसनं कमलासनं लक्ष्म्याश्रितं चतुर्बाहुं लक्ष्मीनारायणं भजे अथ कवचम् ॐ वासुदेवो वतु मे मस्तकं सशिरोरुहं ह्रीं ललाटं सदा पातु लक्ष्मी विष्णुः समन्ततः ह्रसौ नेत्रे वताल्लक्ष्मी गोविन्दो जगतां पतिः ह्रीं नासां सर्वदा पातु लक्ष्मी दामोदरः प्रभुः श्रीं मुखं सततं पातु देवो लक्ष्मी त्रिविक्रमः लक्ष्मीकण्ठं सदा पातु देवो लक्ष्मीजनार्दनः नारायणाय बाहू मे पातु लक्ष्मीगदाग्रजः नमः पार्श्वौ सदा पातु लक्ष्मीनन्दैकनन्दनः अं आं ईं ईं पातु वक्षो ॐ लक्ष्मी त्रिपुरेश्वरः ॐ ॐ ह्रीं ह्रीं पातु कुक्षिं ह्रीं लक्ष्मी गरुडध्वजः ल्रीं ल्रीं ऐं ऐं पातु पृष्ठं ह्रसौ लक्ष्मी नृसिंहकः ॐ औं अं अः पातु नाभिं ह्रीं लक्ष्मी विष्टरश्रवः कं खं गं घं गुदं पातु श्रीं लक्ष्मी कैटभान्तकः चम छम झम झम पातु शिश्रं लक्ष्मी लक्ष्मीश्वरः प्रभुः टं ठं डं ढं कटिं पातु नारायणाय नायकः तं थं दं धं पातु चोरु नमो लक्ष्मी जगत्पतिः पं फं बं भं पातु जानू ॐ ह्रीं लक्ष्मी चतुर्भुजः यं रं लं वं पातु जङ्घे हसौ लक्ष्मी गदाधरः शं शं सं हं पातु गुल्फौ ह्रीं श्रीं लक्ष्मी रथाङ्गभृत् टं क्षः पातौ सदा पातु मूलं लक्ष्मी सहस्रपात् गं यं णं नं मं मे पातु लक्ष्मीशः सकलं वपुः इन्द्रो मां पूर्वतः पातु वह्निर्वह्नौ सदावतु यमो मां दक्षिणे पातु नैऋत्यां निर्ऋतिश्च मां वरुणः पश्चिमे व्यान्मां वायव्येवतु मां मरुत् उत्तरे धनदः पायादैशान्यामीश्वरो वतु वज्रशक्तिदण्डखङ्गपाशयष्टिध्वजाङ्किताः सशूलाः सर्वदा पान्तु दिगीशाः परमार्थदाः अनन्तः पात्वधो नित्यमूर्ध्वे ब्रह्मावताच्च मां दशदिक्षु सदा पातु लक्ष्मीनारायणः प्रभुः प्रभाते पातु मां विष्णुर्मध्याह्ने वासुदेवकः दामोदरो वतात् सायं निषादौ नरसिंहकः सङ्कर्षणोर्धरात्रेव्यात् प्रभातेव्यात् त्रिविक्रमः अनिरुद्धः सर्वकालं विश्वक्सेनश्च सर्वतः रणे राजकुले द्यूते विवादे शत्रुसङ्कटे ॐ ह्रीं ह्सौः ह्रीं श्रीं मूलं लक्ष्मीनारायणोऽवतु ॐ ॐ ॐ रणराजचौररिपुतः पायाच्च मां केशवः ह्रीं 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 हः हा हसौ हस हसौ वह्निर्वतान्माधवः ह्रीं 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 जलपर्वताग्निभयतः पायादनन्तो विभुः श्रीं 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 शशशाललं प्रतिदिनं लक्ष्मीधवः पातु माम् इतीदं कवचं दिव्यं वज्रपञ्जरकाभिधम्
लक्ष्मीनारायणस्येष्टं चतुर्वर्गफलप्रदं सर्वसौभाग्यनिलयं सर्वसारस्वतप्रदं लक्ष्मीसंवदनं तत्त्वा परमार्थरसायनं मन्त्रगर्भं जगत्सारं रहस्यं त्रिदिवौकसां दशवारं पठेत् रात्रौ रतान्ते वैष्णवोत्तमः स्वप्ने वरप्रदं पश्येल्लक्ष्मीनारायणं सुधीः त्रिसन्ध्यं यः पठेन्नित्यं कवचं मन्मुखोदितं स याति परमं धाम वैष्णवं वैष्णवेश्वरः महाचीनपदस्थोऽपि यः पठेदात्मचिन्तकः आनन्दपूरितस्तूर्णं लभेन्मोक्षं स साधकः गन्धाष्टकेन विलिखेत् द्रवौ भूर्जे जपन्मनुं पीतसूत्रेण संवेष्ट्य सौवर्णेनाथ वेष्टयेत् धारयेत् गुटिकां मूर्ध्नि लक्ष्मीनारायणं स्मरन् रणे रिपुन् विजित्याशु कल्याणे गृहमाविशेत् वन्द्या वा काकवन्द्या वा मृतवत्सा च याङ्गना सा बध्नीयान् कण्ठदेशे लभेत् पुत्रांश्चिरायुषः गुरुपदेशतो धृत्वा गुरुं ध्यात्वा मनुं जपन् वर्णलक्षपुरश्चर्या फलमाप्नोति साधकः बहुनोक्तेन किं देवी कवचस्यास्य पार्वती विनानेन न सिद्धि स्यान्मन्त्रस्यास्य महेश्वरी सर्वागमरहस्याढ्यं तत्त्वात्तत्त्वं परात्परम् अभक्ताय न दातव्यं कुचैलाय दुरात्मने दीक्षिताय कुलीनाय स्वशिष्याय महात्मने महाचीनपदस्थाय दातव्यं कवचोत्तमं गुह्यं गोप्यं महादेवी लक्ष्मीनारायणप्रियं वज्रपञ्जरकं वर्म गोपनीयं स्वयोनिवत् गोपनीयं स्वयोनिवत्। श्रीविष्णुस्तोत्रं वागुवाच स्तोत्रेणानेन विप्रेन्द्र स्तुहि नारायणं प्रभुं नान्यथा सर्वतीर्थानां फलं प्राप्स्यसि सुव्रत। मार्कण्डेय उवाच तदेवाख्याहि भगवन् स्तोत्रं तीर्थफलप्रदं येन जप्तेन सकलं तीर्थस्नानफलं लभेत्। वागुवाच जय जय देवदेव जय माधव केशव जय पद्मपलाशाक्ष जय गोविन्द गोपते जय जय पद्मनाभ जय वैकुण्ठवामन जय पद्मऋषिकेश जय दामोदराच्युत जय पद्मेश्वरानन्त जय लोकगुरो जय जय शङ्खगदापाणे जय भूधरसूकर जय यज्ञेशवाराह जय भूधर भूमिप जय योगेश योगज्ञ जय योग प्रवर्तक जय योग प्रवर्तक जय धर्म प्रवर्तक कृतप्रिय जय जय यज्ञेश यज्ञांग जय जय वंदित सद्विज जय नारद सिद्धिद जय पुण्यवतां गेह जय वैदिक भाजन जय जय चतुर्भुज श्री जय देव जय दैत्य भयावह जय सर्वज्ञ सर्वात्मन् जय शंकर शाश्वत जय विष्णु महादेव जय नित्यमधोक्षज प्रसादं कुरु देवेश दर्शयात्य स्वकां तनुं प्रसादं कुरु देवेश दर्शयात्य स्वकां तनुं दर्शयात्य स्वकां तनुं। श्री नरसिंहपुराणे मार्कण्डेयचरित्रे दशमोऽध्यायः। श्री विष्णुस्तोत्रं सम्पूर्णम्। ॐ
श्रीविष्णवे नमः।